हमारे गांव में भगवान श्री रामचंद्र जी के असीम कृपा ले और हमारे गांव के सहयोग एवं क्षेत्रवासी के सहयोग ले भगवान श्री रामचरित मानस 5 खंडी महायज्ञ के आयोजन होते। वो कार्यक्रम में हम पूरा शाह परिवार, पूरा परिवार सहित हम एक कार्यक्रम में जावत हन। वहाँ कथा सुनबो, 5 कुंडी महायज्ञ के परिक्रमा करके हम अपन मनोकामना ल पूर्ण करबो संगवारी। चलो आप सब। जय जय श्री राम। जय जय श्री राम। जय जय श्री राम। सबसे ज़्यादा पहले जाके इसमें करूँगी। जय श्री राम। ईशान कोण से प्रारंभ करिए, बाहर में ईशान कोण। बजरंग बली की जय। देवानां बहुजनां ॐ तमर्याणां प्रथमं पुरसार्युधीमतः दुर्जो when आवह तपचा उपमास्यमिताः सपचजो दिवसं विवः इदं विरोधिक्रमे मेधाविदे पदं मानवोढवत्यमानिपुरे स्वाहा। नमस्ते रुद्रमन्यवतो सैकवे नमः बाहुयामुदे नमः आनन्दगुं हवे हवे स्वानो चौरविद्रं महयामित्रं पुरहो समेन्द्रगुं श्रीनो मधवाधात्मिन्द्रः आगमेन वर्तमानो निवेशयन्नमृतं मत्यञ्च हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन्ता गणानं त्वा गणपतिगुं हवामहे प्रियाणं त्वा प्रियपतिगुं हवामहे निधेन कृपधमासुमजासुकृपधम्मा ॐ यमाय पाणिर्वगे प्रियमदे स्वाहा स्वाहा घर्माय स्वाहा घर्मः पित्रे नमोऽस्तु कृपेभ्यो ये कीटविधवि मनोजे अन्तरिके जे जय। ग्रन्थः प्रथमं जायमानप्रियं समुद्रादिसभापुरीखात तेन च प्रत्याहरण्य बाहुभ्यं महिजातन्ते वायो सासुते आप्यायस्व स्वमेतुते विश्वतः सोममिषं भवापालसङ्गते शिवं मे परुणतुति हवपयाचमृणयत्वामौच्युरासके वचोः पग्रमस्मसधारं वचोः पग्रमस्मधारं मा देवत्वा सविता पुनातु वसोः पवित्रेण सुधारेण स्वाकामधुक्षः ॐ वयगुं सोमरतेन मनस्तनो प्रवृतः प्रजावन्तः सतीमहीयं बृहस्पति अभियतयो हरिहासन्निर्हासकमजने कोजनीलैकमः हितप्रजाजनमानुगणं ब्रह्मा स्वकर्मणः प्राकारमनोरवयं मातैवीशः सवनवन्तपूर्वीयनवरो यथा शता ॐ पूर्वब्रह्मादिविश्वकर्मा ब्रह्मादिशास्त्रेवताभ्यो नमः। अपने अपने संग जल अब छोड़े, अक्षत फूल छोड़े, चंदन लगाए, धूप दीप दिखाए। ॐ अस्तं देवताभ्यो नमः। अस्तम्भं मानवेता ॐ ऊर्ध्वगो गुण उत्तरे सविता ऊर्ध्वं पादस्य धनिता जधस्य कृपागुयामहे। मण्डले सम्प्रवक्ष्यामि। मया मर्घ्यं धूपोऽयं प्रतिगृह्यताम्। स्तंभं मानवेतस्तं तुलसी नागमात्रे नमः। शाखा पन्नादेवताभ्यो नमः। नमस्करोमि। जल छोड़ देंगे। शंकर भगवान की जय। अनेन कृतार्चनेन पूजनेन ब्रह्मादि विश्वकर्मा पर्यन्त 16 देवताः। जल छोड़ दीजिए एक बार। बोलो दुर्गा मैया की जय। पूजन करेंगे। चारों दरवाजे पर खड़े होकर एक तरफ से और चारों ब्राह्मण को बोलो शेरा वाली मैया की जय। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। तदाग्रे वेद पूजनम चालू। ब्राह्मण देवता को तिलक लगा करके वेद पूजन करते हुए। बोलो शेरा वाली मैया की जय। जलमूर्तये नमः, श्रीवेदपुरुषाय नमः। अग्निमीडे पुरोहितं यज्ञस्य देववृत्विजं भवतारं दत्तदातमम्। ॐ ऋग्वेदद्वारविष्णुदेवताभ्यो नमः। ॐ विद्याग्रतो दूरमुदैति दैवं तदुसत्यतथैवैति दूरङ्गमं ज्योतिषां तन्मे मनः शिवदन्तमस्तु। ॐ भूर्भुवस्सुः ऋग्वेदद्वारविष्णुदेवताभ्यो नमः। ॐ नहायाय क्रीडानो हस्यदातये ॐ साम्बेद्वारविष्णुदेवताभ्यो नमः। ॐ तन्नो देवी भवन्तु। ॐ भूर्भुवस्सुः द्वारस्यैवनन्दे पूजयामि साकादिष्टार्थदेवताभ्यो। बोलो दुर्गा मैया की जय। रस्सी करना। कैसे देखा थे? चल चल चल, समय नहीं। उसके बाद अपने धरती माता का पूजा करेंगे, अंतरिक्ष के स्वामी आकाश का पूजन करेंगे। ओम महेश्वरूपे दयता बोलो शंकर भगवान की जय। जय। जय महादेव की जय। जय। शंकर भगवान की जय। नमस्ते भावना। बोलो शंकर भगवान की जय। जय जय महादेव की जय। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। गुरु शंकर भगवान की जय। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। बोलो शंकर भगवान की जय। जय। हर हर महादेव। हर हर महादेव। हर हर महादेव। हर हर महादेव। बोलो नंदी महाराज की जय। बोलो राम भगवान की जय। बोलो राधा कृष्ण मंदिर की। दुर्गा मैया की। भैया जान भैया जान होगा भैया। ए, बोलो शंकर भगवान की। ॐ कृष्णाय वासुदेवाय हरे परमात्मने नमः। प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। बोलो श्री कृष्णचंद्र महाराज की जय। वो काकू बोलो राधा रानी की जय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमो रुद्राय नमः। ॐ नमो भगवते रुद्राय नमः। ॐ नमो भगवते रुद्राय नमः। परिवाराय सायुधाय स्वस्तिकाय मम समर्पयामि भूवाय परिवार समस्त ग्रामवासीनां छत्तीसगढ़ राज्यवासीनां कवरदाचन्द्रवासीनां सारा ग्रामवासीनां ध्येयाय कन्ना शान्ति कन्ना पुष्टि कन्ना तुष्टि कन्ना निर्विघ्न कन्ना बन्ध व्यवहार बुद्धि कन्ना वन्दाता भवता अनेन पूजन भृगप्रदानेन वायुवर्ण विस्पदाकाच्ययन्तां नमवात्माग्र उत्तरे आश्रमाय साङ्गाय परिवाराय सायुधाय सुरक्षिताय मम समीपनिमाकमस्तबलं समर्पयामि घोषो बलिं भक्ता बच्चा मोर परिवार दृश्यानां समस्त ग्रामवासीनां छत्तीसगढ़ राज्यवासीनां कवर्धा पूजये। ॐ तमेधानन्दं हुमहे वयं मा पोखानुरावेदतामसुदेवचितापायुवदाय कृष्णप्रदकामानन्दकाभ्यामधर्मोच्चाराभ्यगन्धाख्यपुष्पाणि समर्पयामि दानाय साङ्गाय परिवाराय सायुधाय सत्याय मम सतीं समर्पयामि भोवितानं वयमुक्तक्षत्रं रक्षा अत्र ज्ञानां समस्त ग्रामवासीनां गृहे कर्ता शान्तिकर्ता पुष्टिकर्ता तुष्टिकर्ता निर्विघ्नकर्ता बन्धव्यपारकर्ता बन्धाता भवता अनेन पूजन दिक्पाल नवम दिक्पाल ब्रह्माण पूजये। ब्रह्मज्ञानं धनमं पुरसार्विधेमनः सविजोमेन आवह सुप्रजा सोमासिक्षाः सविजोमसुदैवः ॐ भूर्भुवस्सुः ब्रह्मणि रक्षणधत्ताकामालधत्ताकाभ्यां मोक्षोच्चाराधेगन्धात्मवाणि समर्पयामि ब्रह्मणे साङ्गाय परिवाराय सायुधाय स्वस्तिकाय एवं सतीन्द्रिवागभक्तबलिं समर्पयामि भो ब्रह्माबलिमक्षचन्द्रं रक्ष्यामो परिवारस्य कुटुम्बं साक्षात् भवता अनेन पूजन ब्रह्मा प्रियता। दशम दिक्पालानन्दं पूजयन्त्यो नरभूमिनो भुवानिकरानिवेशविनिखानप्रतापृथिव्यै नमः ध्यानपुष्पाणि समर्पयामि। राज्यवासीनां कुबीरधाम जनपदवासीनां गोवर्धनचन्द्रवासीनां काराग्रामवासीनां महायाज्ञे समस्तदानदात्रेणां सहयोगिनां चरितपरिश्रमाणां गृहेयायुकर्ता शान्तिकर्ता पुष्टिकर्ता तुष्टिकर्ता नैर्विघ्नकर्ता बन्धुविपादवृद्धिकर्ता वरदाता भवत। तथाग्रे महाफलपूजनम् ॐ ब्रह्मज्ञानं प्रथमं गुणसारिधीमनः दुर्जोमेन आवह समुद्या उपमास्यन्ताः ततः ॐ महादुष्कदम्बणे नमः। सर्वोच्चाय धीमानि समर्पयामि। सार्वभौतिकुलिनां कार्यक्रमगवः देव्यो दशराजन्त भगक्षिणानुभवते जन्तसोते जन्तसोत्साहा देव्यो नमोऽस्तु नमन्तु तेन हृदयन्तु तेजन्ति समर्पणोद्वेषितमे काञ्चन्ते स्वाहा। ॐ भूर्भुवस्सु सार्वभौतिकाधिपतिरुद्रेभ्यो देवबलिं सम्पूजयामि। नमस्करोमि। अनेन पूजेन महापुरुषमा प्रियतां धममा सागरे हनुमध्वजपूजनम्। ॐ निश्चय प्रेम प्रतीति के विनय करे सजना कारण सकल शुभ सिद्ध करे हनुमान। ओम हनुमते नमः। एक बार फिर हनुमान जी महाराज की जय। श्रीवागं हेमशैलावदेहं गमजवनकृशानो ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। ॐ हं हनुमते नमः। हनुमदेवताभ्यो नमः। हनुमति राम दुलारे आन परायत तेरे द्वारे हे बजरंग बली हनुमान हे महावीर करो कल्याण हे महावीर जाओ बाहर जाओ। तीनों लोक तेरा उजियारा दुखियों का तूने काज सवारा तीनों लोक उधर जाना मतलब चलो डाक जाओ। दुखियों का तूने काज सवारा हे जगवंदन केसरी नंदन हे जगवंदन केसरी नंदन कष्ट हरो हे कृपा निधान कष्ट हरो हे कृपा निधान मंगल मूर्ति राम दुलारी आन पड़ायब तेरे द्वारे हे बजरंग बली हनुमान हे महावीर करो कल्याण हे महावीर करो कल्याण तेरे द्वारे जो भी आया खाली नहीं कोई लौटाया तेरे द्वारे जो भी आया खाली नहीं कोई लौटाया दुर्गम काज बनावन हारे दुर्गम काज बनावन हारे मंगलमय दीजो वरदान मंगलमय दीजो वरदान मंगल मूर्ति राम दुलारे आन पड़ायब। तेरे द्वारे हे बजरंग बली हनुमान, हे महावीर करो कल्याण, हे महावीर करो कल्याण। तेरा सुमिरन हनुमत बीरा, नासे रोग हरे। भोग हरे सब पीरा। राम लखन सीता मन बसिया, राम लखन सीता मन बसिया, शरण पड़े ता कीजे ध्यान, शरण पड़े का कीजे ध्यान। मंगल मूर्ति राम दुलारे, करो कल्याण, हे महावीर करो कल्याण। जय हनुमान जी महाराज की जय, श्री बालाजी सरकार की जय। स्थान देवानां पूजनं शाम सदाशिवस्य पूजनम् असितगिरिसमं स्यात् हित्वा नारदा सर्वकालं सर्वितवगुणानां भेषपालं मयापि शानन्दमानन्दवनेव सुन्दं मानन्दकन्दं मतबाहुपद्ये। ॐ चढ़ाना तो किसी पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं राजूटमध्ये सुरजगाङ्गवारिं महादेवमेकपाक्षमिवर्षवहनी त्रिनेत्रं सदा नन्दनीते प्रभुं पञ्चताङ्गं भवानी नरकं भजे पञ्चवक्त्रं महेशान सोवे जटाजूटदा। महादेव की जय। न जाता समाप्ते न चन्द्रा न नेत्रा, न कृष्णो न सीता न देशो न वेशो, न यस्यास्ति मूर्ते त्रिमूर्ते। अजं शाश्वतं कारणं कारणानां भासकानां तुरीयं तमः पारमाद्यं सहीनं सभके परं पावनं जये सहीनौ। नमस्ते नमस्ते विभो विश्ववरदे, नमस्ते नमस्ते चिदानन्द। न चापो न वह्ने न वायो, न जाता समास्ते न चन्द्रा न निद्रा, न कृष्णो न देशो, न यस्यास्ति मूर्ते त्रिमूर्ते नवीने। भासकानां तुरीयं तमः पारमाद्यं सहीनं प्रपद्ये परं पावनं जये सहीनम्। नमः पार्वतीपतये हर हर महादेव शंभो। उस पुण्य जय श्री राम। और धरती। विज्ञान का वजूद है भगवान की बदौलत, विज्ञान का वजूद है भगवान है इस जान की बदौलत। भगवान की जय। ये पुरुष भगवान। जयराम जयराम जयराम। फोटो काम करे आपको वहाँ तो देख ले छोटे भैया तो पापा बड़ा तीनों जन देवीं सरस्वतीं व्यासं ततो जयमुदीरये। जय जय श्री राधारमण जय जय नवकिशोर जय मखन चोर। यज्ञ पुरुषाय नमः। श्री सीतारामचंद्र चरण कमलेभ्यो नमः। हाय कर दे, बाय कर दे चाचा। की दाना या चावल से कर सकते हैं। विद्यार्थियों को विद्या प्राप्ति के लिए सफेद पुष्प से, लक्ष्मी प्राप्ति के लिए लाल फूल से, पुत्र प्राप्ति के लिए नारियल में वह धागा यज्ञशाला में किसी भी ब्राह्मण देवता को दे दे, वह अग्निकुंड में डाल दिया जाएगा। आपके सभी रोग व्याधि समाप्त हो जाएंगे। तो आप सभी भगवान की कृपा को प्राप्त करने के लिए, वैवाहिक समस्या के लिए हल्दी, आपकी जो भी इच्छा है, जो समस्या है।